हरिओं दशकम 77 सैरंध्रियास्तदनु चिरं स्मरातुरायाः यातो भूः सुललितमुद्धवेन सार्धम् आवासं त्वदुपगमोत्सवं सदैव ध्यायन्त्याह प्रतिदिनवाससज्जिकायाः उपगते त्वयि पूर्णमनोरथां प्रमदसंभ्रमकं प्रपयोधराम् विविधमनानाम् आदधातीं मुद रहसीतां रमयां च कृशे सुखम् पृष्टावरं पुनरसाववृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेत् बुद्ध एव काम् सामीप्यमस्त्वनिशमीत्यपि नाब्रवीत् किम् ततो भवान् देव निशासु कासुचित् मृघीदृशं तां निभृतं विनोदयन् अदादुपशुक्ल इति श्रुतं सुतं सनारदत्सत्वत तन्त्रविद्बभौ अक्रूरमन्दिरमितोत्थ बलोद्धवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन एनं विसृज्य विपिनागतपाण्डवेयवृत्तं विवेधित तथा धृतराष्ट्रचेष्टाम् विघाताज्जामातुः परमसुहृदो भोजनृपपतेः जरासन्धेरुन्धधि अनवधिरुषान्धेत्थमतुराम् रथाद्वैः दौर्लब्धैः कतिपयफलस्त्वं बलयुतः त्रयोविंशत्यक्षोहिणी तदुपनीतं समाहृताः बद्धं बलादथ बलेन बलोत्थरं त्वं भूयो बलोद्यमरसेन मुमोचितैनं निःशेषदिग्गजय समाहृतविश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवंस्तदानीम् भग्नः सलग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धं त्वया वैधित षोडश कृत्व एवम् अक्षोहिणी शिवशिवास्य जङ्घथ विष्णो सम्भूयसैकनवती त्रिशतं तदानीम् अष्टादशेऽस्य समरे समुपेयुषि त्वं दृष्ट्वा पुरोथ यवनं यवनत्रिकोट्या त्वष्ट्रा विधाप्य पुरमाशु पयोधि मध्ये तत्राथ योगबलतः स्वजनान् अनैप्शीः पद्भ्यां त्वं पद्ममाली चकित इव पुरान्निर्गतो दावमानो म्लेच्छेनानुयातो वधसुकृतविहीनेन शैलेन लैषीः सुप्तेनाङ्घ्र्याहतेन धृतमथ मुचुकुन्देन भस्मीकृतेऽस्मिन् भूपायस्मै गुहान्ते सुललितवपुष तस्थिषे भक्तिभाजे ऐक्ष्वाकोऽहं विरक्तोऽस्म्यखिल नृपसुखे तत्प्रसादैककाङ्क्षी हा देवेति स्तुवन्तम् वरविततिशूतं विस्पृहं वीक्ष्य हृष्यन् मुक्ते स्तुल्याञ्च भक्तिं धतु सकलमलां मोक्षमप्याशुदत्वा कार्यं हिंसा विशुद्धै तपैति च तदा प्रार्थलोकप्रतीत्यै तदनु मथुरां गत्वा हत्वा चमुं यावनाहृताम् मगधपतिना मार्गे सैन्यैः पुरेव निवारितः चरमविजयं तर्पायस्मै प्रदाय पालयितो जलधिनगरीं यातो वातालयेश्वरः पाहि माम् नारायणाखिलगुरो भगवन्नमस्ते।